कृपा सिंधो शृण्वतां पापनाशनम्। श्रीनारायण उवाच स्वकीयचरितं श्रुत्वा प्राक्तनं च गीताननं राजानं पुनरेवाह वाल्मीकि श्रवणोत्सुकम्। वाल्मीकिरुवाच इति तः शीतलवाच क्षमाकर्ण्य प्रिया मुखात् सुदेवो धैर्यमालम्ब्य हरौ चित्तमधारयत। निःश्वस्य दीनवदनो यद्भाव्यं तद्भविष्यति इति निश्चित्य मनसा पुष्पाद्यर्थं वनं ययौ। एवं कृतवतस्तस्य कियान् कालो गतक्रमात् समिधकुशफलाद्यर्थं कदाचित् काननं ययौ। सुदेवो मनसा ध्यायद् हरिपादसरोरुहं तस्मिन्नेव दिने गच्छद वापीं सूनु सुहृद्भृतः। प्रविश्य वापीं चिक्रीडे वयस्य हि सा वारिणी जलयन्त्रैः क्षिपणवारी बालकेषु स्मयन् मुहुः। जले क्रीडां मुहुः कुर्वन् ग्रीष्मे मोदमुपाययौ। एवं सर्वेषु बालेषु क्रीडत्सु प्रेमनिर्भरम्। अगाधसलिले तिष्ठन् बालकैरुपमर्दितः शपलायनमन्विच्छन् सुहृद्वर्गभयाद्रुतम्। विधिनानोदितस्तत्र नियम्य श्वासमात्मनः मज्जागातो येषौ वञ्चयन्नात्मनः सखिनः। तत्रापि व्याकुलीभूय ततो निर्गन्तुमुन्मनः सहसा मृतिमापन्नः कुमारो गाधवारिणी। जलादनिर्गतं वीक्ष्य सर्वे चकितमानसा समानवयसः सर्वे आह कृत्वा प्रधावितः। गौतम्यै कथयामासुर्यच्छोकपरायणः वज्रपातसमां वाचं बालानामनति प्रियाम्। श्रुत्वा भूमौ पपातासु गौतमी पुत्रवत्सला एतस्मिन्नेव समये वनाद् विप्रः समाययौ। निशम्य पुत्रमरणं त्वष्ट्येवा वपतद्भुवि तद उत्थाय तौ विप्र दम्पती वापिकां गतौ। मृतं पुत्रं समालिङ्ग्य स्वाङ्के कृत्वा कलेवरम् सुदेवः पुत्रवदनं चुचुम्ब स मुहुर्मुहुः। ततः स्वाङ्के स्थितं पुत्रं मृतं वीक्ष्यन् मुहुर्मुहुः सरोदन् विलपन्नेव गद्गदाक्षरमुचिवान्। सुदेव उवाच वद पुत्र शुभां वाणीं मम शोकविनाशिनीं शीतलां ललितां वत्स मनसो मोदमावह। विहाय पितरौ वृद्धौ न त्वं गन्तुमिहार्हसि वत्सौ वयत्ते मित्रं वेदाध्ययनहेतवे। मुदा वयत्युपाध्याय स्वामध्यापनहेतवे। तूर्णमुत्तिष्ठ हे पुत्र कथं सुप्तोऽसि साम्प्रतम्। त्वं विहाय न गच्छामि गृहे किं मे प्रयोजनम्। शून्यारण्यमिवाद्यैव त्वदृते सदनं मम। वनेऽपि नैव गच्छामि गमने किं प्रयोजनम्। फलमूलप्रियस्त्वं चेन्न तिष्ठसि ममाग्रतः। न मया चरितं गर्ह्यं ब्रह्महत्यापि नोत्कृता येन कर्म विपाकेन पुत्रो मे निधनं गतः।